श्रीमान् वेङ्कटनाथार्य कविताज्ञकेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि श्रीविष्णुचित्तकुलनन्दनकल्पवल्लीं श्रीरङ्गराजहरिचन्दनयोगदिस्यां साक्षात् क्षमां करुणया कमलाभिवान्यां गोदामनन्यशरणशरणं प्रपद्ये श्रीविष्णुचित्तकुलनन्दनकल्पवल्लीं श्रीरङ्गराजहरिचन्दनयोगदिस्यां साक्षात् क्षमां करुणया कमलाभिवान्यां गोदामनन्यशरणशरणं प्रपद्ये वैदेशिकस्तुतिगरामविभूयसेनां वन्येषु मादिमहिमानहिमाधुसान्ते इत्थं वदन्तमहिमां सहसैव गोदे मौनद्रुहो मुहुरयन्ति गुणास्तुदीयः त्वप्रेयसश्रवणयो ममृदायमानां तुल्यां तुदीयमणिनूपुरसिञ्चितानां गोदे तमेव जननी ततविष्णुवारहां वाचां प्रसन्नमधुरां मम संविदेहि कृष्णान्वयेन दधिं यमुनानुभावं तीर्थे यदावदवगाख्य सरस्वतीन्ते गोदे विगस्वरदिह्यां भवती कटाक्षात् वासस्फुरन्ति मकरन्दमुजकवीनाम् अस्मादिशामभजिदौ शिरदीक्षितानां अन्नायि देवि दयिदे यतसो मुहुन्तः तन्निश्चितं नियमितस्तौमोटिताम्ना तन्त्रे निनादमधुरैश्च गिरां निकुम्भैः शोणाधरेऽपि कुचयोरवितुङ्गभद्रा वाचां प्रभावगवेऽपि सरस्वती त्वम् अप्राकृते अभृजे विरजा सुभावात् गोदा विदेवि कमितुः ननु नर्मदासि वल्मीगदश्रवणदयो वसुधास्मनस्ते जातो बभूव समुनिः गविसारुवर्मः गोदे किमद्भुतमिदं यतमी स्वतन्ते भक्ता रवीन्द्रमकरन्दनिभा प्रबन्धः भोक्तुं तव प्रियतमं भवतीव गोदे भक्तिं निजां प्रणिह्य भावनया गृहन्तः उच्चावजै विरगसङ्गमजैरुदन्तै शृङ्गारयन्ति हृदयं गुरवस्तुतीयः मादसमुच्युतवती मधुविष्णुचित्तं विश्वोपजीव्यमृतं वससा दुहानां तावत्तिजं विमृजेर्वमूर्तिमन्यां सन्दपयोधि दिग्धुतगदाविदस्त्वां तादस्तुते मधुपितः सुतले सवस्यात् कह्नामुदे सुतिसदे अनवाप्तपूर्वं तन्मूढिगन्धसुभगा उपहृत्यमालां लेभे महत्तरमदानुगुणं प्रसादं इद्यक्षणापि परिभद्रमपुण्यलभ्या सर्वोत्तरा भवति देवतावावतारात् यत्रैव रङ्गपदिना बहुमानपूर्वं निद्रानिनाविनिहितं निहिरा कटाक्षः प्रायेण देव भवति व्यपदेशयोगात् गोदावरी जगदिदं वयसा पुनीदे यस्सां समेत्य समयेषु शिरन्निवासात् भागीरथिप्रभृतयोऽपि भवन्ति पुण्यः नागेशयसुतनुपक्षिरतः कदन्ते जातस्वयं वरपतिः पुरुषः पुराणः एवं विधा समुचितं प्रणयं भवद्याः सन्दरिसैन्ध्यपर्यासहिरसहीनां त्वद्भुक्तमाल्यचुरभिकदचारुमौढे हित्वा भुजान्द्रकथामिव वैजयन्ति प्रत्युत्थवे श्रमिदा प्रतिकासलोला परहासभद्ररुचिमारिजयन्ति भृङ्गः आमोदवद्यपि सदा हृदयङ्गमाभि आकान्वितापि ललितापि गुणोत्तराभि मौढ्यसुजा तव मुकुन्दगिरीडभाजा गोदे भवत्तद्रिदाकुलु वैजयन्ति नन्होळिदावन विभो सरसा गृहीते स्वच्छन्दकल्पितसबीधरसप्रमोदः मञ्जुस्वना मधुलिहो विदधे स्वयन्ते स्वायंवरं कविमङ्गलदुर्यघोषं विश्वायमानरचसा कमलेन नाभो भट्टस्थले स कमलास्तनसन्दनेन आमोदितोऽपि निगमे विभुरङ्घ्रियुग्मे दत्ते निधेन शिरसा तौमौळिमालां चूडापदेन परिहिह्य तवोत्तरीयं मालाममित्तदलगेरदिवास्य दत्तां प्रायेण रङ्गपदिरेश विबद्धि गोदे सौभाग्यसम्पदभिषेकमहाधिकारं तुङ्गैरहित्यमयिरः स्वयमुक्तमाङ्गैः यं सर्वगन्धैर्यं सादरमुद्वहन्ति आमोदमन्यमधिगच्छति मालिकाभिः शोभित्तुदीयकुटिलालकवासिदाभिः धन्ये संस्कृतजगदां प्रदमुक्तमाङ्गै तन्मूलिमाल्यवरसं वर्णेन भूयः
इन्दीवर सजमिव ददति तुदीयानि आके कराणि बहुमानि विलोहितानि रङ्गे सरस्वतवच प्रणयानुबन्धान् अन्योन्यमालपरवित्तमविष्टुवन्तः वाचालयन्ति वसुधेर्हस्त्ररोगीं न्यूनादिगद्धसमदा विषयैर्विवादैः दूर्वादलप्रदमिहा तव देहगान्त्या गोरोचना रुचिर्या च रुचेन्द्रिया आसीदनुज्युतशिखावळकण्ठशोभं माङ्गल्यदामृतमृतां मधुवैरिगात्रम् अच्छं समज्ज निगमै निगमप्रसूनैः नादं तया कमलया च समेवांसं मादशिरं निरवसन् निजमादिराज्यं मान्यामनुप्रभृतयोऽपि महिषिदस्ते आद्रापराधविरक्षणार्थं रङ्गे सरस्वरमया विनिवेद्यमाने पार्श्वे भर्त्र भवति यदि तत्र नासीत् प्रायेण देवी वदनं परिवर्तितं स्यात् गोदे गुणै अवनिहन् वरदापराधान् वृक्षे एव तपभोगरसानुकूलः कर्मानुबन्ध्यफलदानदस्य वत्तुः स्वादन्त्ये दुर्वसिनमर्मपिता निदानं रङ्गे दलितगुणवतो रमयैव गोदे कृष्णाम्बुधस्य गणिहां कृपया सुविष्ट्या दौर्गद्य दुर्विषविनाशसुधानुदीन्तां सन्दप्रबद्धतमयन् नजरेण जावान् जादापरापि वयामनगम्य गोदे गोत्रीयते तमसि युक्तमिदं भवद्यः वाक्सलनिर्भरतया जननी कुमारं स्तन्नेन वद्द इति दष्टभयोदराभिः सदमकमणिनीलाचारुकल्लारहस्ता स्तनवरनमिदाङ्गी सान्द्रवाक्सल्यसिन्धुः अलगविलयिताभिः सिब्बिरागिष्टनाद विलसिति इति गोदा विष्णुचित्तात्मजानः सदमकमणिनीलाचारुकल्लारहस्ता स्तनवरनमिदाङ्गी सान्द्रवाक्सल्यसिन्धुः अलगविलयिताभिः सिब्बिरागिष्टनाद विलसिति इति गोदा विष्णुचित्तात्मजानः इति विसवदे उत्थितां वेङ्कटेश बहुगुणरमणीया भक्तिगोदास्तुतीयः सवपति बहुमान्या श्रीमदो रङ्गबद्धुः चरणकमलसेवां शाश्वतीमभ्युपैष्यन् इति विकसितभक्ते उत्थितां वेङ्कटेश बहुगुणरमणीया भक्तिगोदास्तुतीयः सवपति बहुमान्यः श्रीमदो रङ्गबद्धुः चरणकमलसेवां शाश्वतीमभ्युपैष्यन् कविताकिकसिंहाय कल्याणगुणशालिने श्रीमदे वेङ्कटेशाय वेदान्तगुरवे नमः वादिदेवशिरोभङ्गभञ्जनपराक्रम श्रीमान् वेङ्कटनाथार्य शिरं विजयितां भुविः।